ॐ श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Now we are practicing chapter 3, 39th words. Just repeat after me 3 times. Avritam jnanametena आवृतं ज्ञानमेतेन आवृतं ज्ञानमेतेन आवृतं ज्ञानमेतेन jnanino nityavairina ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय कामरूपेण कौन्तेय कामरूपेण कौन्तेय कामरूपेण कौन्तेय दुष्पूरेणानलेन च दुष्पू दुष्पूरेण नलेन नलेन च दुष्पू दुष्पूरेण see दुष्पूरेण दुष्पूरेणा नलेन ana sound and then those two are normal nas ओके दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च कामरूपेण कौन्तेय दुष्पूरेणानलेन च कामरूपेण कौन्तेय दुष्पूरेणानलेन च कामरूपेण कौन्तेय दुष्पूरेणानलेन च कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण दुष्पूर दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणेन दुष्पूरेणा दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च दुष्पूरेणानलेन च okay one more last time we'll say आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च very good hari om tat sat